श्रीहरिध्यानस्तोत्र आदौ प्रेमवती वृषांगजननं सन्नेकतीर्थाटनं दुष्कर्मोपशमं च साधुशरणं सद्धर्मसंस्थापनं हिंसावर्जितभूरियज्ञकरणं मूर्तिप्रतिष्ठापनम् आर्यस्थापनमक्षराख्यगमनं सत्सङ्गसज्जीवनं स्नातं चन्दनचर्चितं निजजनैः पुष्पस्त्रजालं कृतं प्रातः सूर्यमयूखसेवितमुखं श्रीचन्द्रशालोपरि धृत्वा रोटकमेकपाणितलके पङ्क्त्यान्यहस्तेन तं पुञ्जानं प्रविलोक्य सेवकगणान् वन्दे सदा स्वामिनम्। अथ मनसि शनैः स्थिरत्वमाप्ते भगवति मानुषमूर्ति वासुदेवे निजहृदि पृथगेकमेकमङ्गं चरणतलादिविचिन्त्यमस्य पुंसाम् निजहृदि दृशिगोचरे तदीये ह्यवयवय एककेके पृथक् च चपलमपि मनः स्थिरं विधेयं व्रजति लयं खलु तेन तन्मलौघः ध्वजकमलकयवाङ्कुशोर्ध्वरेखा प्रमुखसुलक्षणलक्षिते च रम्ये अतिशयमृदुले च यावकाभे चरणतले मनसास्य चिन्तनीये अरुणनख शशाङ्कराजिकान्त्या हृतनिजचिन्तकहृत्तमोङ्घ्रियुगमं क्रमलघुसमकोमलाङ्गुलीभिर्हृतनवपल्लवकान्ति चास्य चिन्त्यं निजजनमनसः प्रहर्षणार्थं परिधृतनूपुरसिञ्चितातिरम्यं स्वगतनिजजननाक्षिवृत्तिचोरं चरणयुगं हृदि चिन्तनीयमस्य किसलय मृदुले सुवृत्तजङ्घे क्रमपृथुलेऽथ सुवर्तुलौ च जानु करिकर सदृशं समं च पीनं निजहृदि शक्तियुगं च चिन्त्यमस्य मृदुघनसितसूक्ष्मदीर्घवासः परिदधदुत्तमहेमकाञ्चिनद्धं पृथुलकटियुगं च चिन्तनीयं निजहृदये चिरमस्य भक्तभर्तुः उदरमपि लसदवलित्रयान्तर गतशुभसभ्रमनिम्ननाभिकूपं हृदयमुरुसुगन्धिपुष्पहारं समविततं हृदि चिन्त्यमस्य तुङ्गं कनककटकशृङ्खलोर्मिकाभिर्लसदरुणां च निभं करद्वयं च दृढतरमतिरम्यबाहुयुगमं निजहृदयेस्य विचिन्त्यमङ्गदाढ्यं विविधमणिविशुद्धहेमसूत्र ग्रथितसुमौक्तिकहारहारिकण्ठः विगतशशकलाङ्क आस्य चन्द्रः स्त्रियमनसि सास्य चिरं च चिन्तनीयं मितहसितविशर्पिदन्तकान्ति प्रथनसमुज्ज्वलगण्डयुगममस्य नवनलिनदलायतं विचिन्त्यं निजहृदि चञ्चललोचनद्वयं च श्रवणयुगलमस्य कुण्डलश्रीर्बहुविधवष्पवयावतं च रम्यं तरदलघुविशालभालराजात् सतिलककुङ्कुमचन्द्रकश्च चिन्त्यः असिततिलकलक्ष्म्यदक्षगण्डे तिलकुसुमोत्तमनासिकान्तिकेऽस्ति विलसदसितबिन्दुरस्य वामे श्रवणपुटे भवतीति चिन्तनीयः विविधकुसुमशेखरालिराजत पटमुकुटं च शिरोस्य चिन्तयित्वा
वदनकमलमेव चिन्तकेन स्मितमधुरं चिरकालमस्य चिन्तम्। श्रीविष्णुकवचस्तोत्र शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्सांगं कौस्तुभोद्भासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं शशंखचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्तात् सदा पादौ पातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरो पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः हास्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषसागी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः। इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजापयत काले स्यात् परश्चाक्षरं परं त्रिसन्ध्यं यः पठेत् शुद्धः सर्वत्र विजयी भवेत्। श्रीनारायण स्तोत्र। नमो नमस्ते भगवज्जगद्गुरो नारायणाप्राकृत दिव्यमूर्ते अनंत कल्याण गुणाकरस्त्वं दासे मयि प्रीततरस्य दास्याः त्वं वासुदेवोऽसि जगन्निवासः क्षेमाय लोकस्य तपः करोसि योगेश्वरेषोपशमस्त आत्मा रामाधिपस्त्वं परहंस सद्गुरुः विभुरऋषीणां वृषभोऽक्षरात्मा जीवेश्वराणां च नियामकोऽसि साक्षी महापुरुष आत्मतन्त्रः कालो भवद्यद भ्रुकुटेर्महाश्च सर्गादिलीला जगतां त्वमीश करोषि माया पुरुषात्मनेव तथाप्यकर्ता ननु निर्गुणोऽसि भूमा परब्रह्म परात्परश्च सत्यः स्वयं ज्योतिरतर्क्यशक्तिस्त्वं ब्रह्मभूतात्मविचिन्त्य मूर्तिः बृहद्व्रताचार्य महामुनीन्द्र कंदर्पदर्पा परहरा प्रताप तपस्विनां ये रिपवः प्रसिद्धाः क्रोधो रसो मत्सरलोभमुख्याः अप्याश्रमं तेऽपि कदापि वेष्टुं नेमं शमाह्येष तव प्रतापः। छन्दोमयो ज्ञानमयो मृताध्वा धर्मात्मको धर्म सर्गाभिपोष्टा उन्मूलिता धर्म सर्गो महात्मा
त्वमव्ययश्चाक्षयो व्यक्तबन्धुः निर्दोषरूपस्य तवाखिलाः क्रिया भवन्ति वै निर्गुणा निर्गुणस्य धर्मार्थकामेप्सुभिरर्चनीयस्त्वमीश्वरो नाथ मुमुक्षुभिश्च त्वमकालमायायमसंसृतिभ्यो महाभयात् पातुक्मेकः समर्थः भक्तापराधाननवेक्ष्यमाणो महादयालुः किल भक्तवत्सलः धृतावतारस्य हि नाम मात्रं रूपं च वा यः स्मरेदन्तकाले सोऽपि प्रभो घोरमहागसङ्घात् सद्यो विमुक्तो दिवमाशु याति तं त्वां विहायात्र तु यो मनुष्यो देहे त्रिधातावपि दैहिकेषु जायात्मयज्ञातिधनेषु संजते समाययावञ्चित एव मूढः त्वद्भक्तियोग्यो नरदेह एव यम कामयन्तेऽपि च नाकसंस्थः त्वद्भक्तिहीनहं हि दिवोऽपि सौख्यमहं तु जाने नरकेण तुल्यं तपस्त्रिलोक्याः कुरुषे सुखाय तत्रापि ते भारतवासि पुंषु अनुग्रहो भूरितरो यदत्र कृतावतारो विचरन् विराजसे तस्याश्रयं ये तव नात्र कुर्वते त एव शास्त्रे सुमता कृतघ्नाः अतस्तवैकाश्रयमेव बाळं कुर्वत्यजस्रं मयि तेऽस्तु तुष्टिः आदौ प्रेमवती वृषाङ्गजननं सन्नेकतीर्थाटनं दुष्कर्मोपशमं च साधुशरणं सद्धर्मसंस्थापनं हिंसावर्जित भूरि यज्ञकरणं मूर्तिप्रतिष्ठापनम् आर्यस्थापनमक्षराख्यगमनं सत्सङ्गि सज्जीवनम् स्नातं चन्दनचर्चितं निजजनैः पुष्पस्त्रजालं कृतं प्रातः सूर्यमयूखसेवितमुखं श्रीचन्द्रशालोपरि धृत्वा रोटकमेकपाणितलके पङ्क्त्यान्यहस्तेन तं पुञ्जानं प्रविलोक्य सेवकगणान् वन्दे सदा स्वामिनम् अथ मनसि शनैः स्थिरत्वमाप्ते भगवति मानुषमूर्ति वासुदेवे निज हृदि पृथगेकमेकमङ्गं चरणतलादिविचिन्त्यमस्य पुंसां निज हृदि दृष्टिगोचरे तदीये ह्यवयवय एककेके पृथक् च चपलमपि मनः स्थिरं विधेयं व्रजति लयं खलु तेन तन्मलौघः ध्वजकमलकयवाङ्कुशोर्ध्वरेखा प्रमुखसुलक्षणलक्षिते च रम्ये अतिशयमृदुले च यावकाभे चरणतले मनसास्य चिन्तनीये अरुणनखशशाङ्कराजिकान्त्या हृतनिजचिन्तकहृत्तमोङ्घ्रियुगमं क्रमलघुसमकोमलाङ्गुलीभिर्हृतनवपल्लवकान्ति चास्य चिन्त्यं निजजनमनसः प्रहर्षणार्थं परिधृतनूपुरसिञ्चितातिरम्यं स्वगतनिजजननाक्षिवृत्तिचोरं चरणयुगं हृदि चिन्तनीयमस्य किसलय मृदुले सुवृत्तजङ्घे क्रमपृथुलेथ सुवर्तुलौ च जानु करिकर सदृशं समं च पीनं निज हृदि शक्तियुगं च चिन्त्यमस्य मृदुघनसित सूक्ष्म दीर्घवासः परिदधदुत्तम हेम काञ्चिनद्धं पृथुलकटियुगं च चिन्तनीयं निज हृदये चिरमस्य भक्तभर्तुः उदरमपि लसदवलित्रयान्तर
गतशुभसभ्रमनिम्ननाभिकूपम् हृदयमुरुसुगन्धिपुष्पहारम् समविततं हृदि चिन्त्यमस्य तुङ्गम् कनककटकशृङ्खलोर्मिकाभिर्लसदरुणां च निभं करद्वयं च दृढतरमतिरम्य बाहुयुगमम् निजहृदयेस्य विचिन्त्य मङ्गदाढ्यम् विविधमणिविशुद्धहेमसूत्र ग्रथितसुमौक्तिकहारहारिकण्ठः विगतशशकलाङ्क आस्य चन्द्रः स्त्रियमनसि सास्य चिरञ्च चिन्तनीयम् मितहसितविशर्पिदन्तकान्ति प्रथनसमुज्ज्वलगण्डयुगममस्य नवनलिनदलायतं विचिन्त्यम् निजहृदि चञ्चललोचनद्वयं च श्रवणयुगलमस्य कुण्डलश्रीर्बहुविधवस्पुवयावतं च रम्यम् तरदलघुविशालभालराजात् सतिलककुङ्कुमचन्द्रकश्च चिन्त्यः असिततिलकलक्ष्म्यदक्षगण्डे तिलकुसुमोत्तमनासिकान्तिकेऽस्ति विलसदसितबिन्दुरस्य वामे श्रवणपुटे भवतीति चिन्तनीयः विविधकुसुमशेखरालिराजत पटमुकुटं च शिरोस्य चिन्तयित्वा वदनकमलमेव चिन्तकेन स्मितमधुरं चिरकालमस्य चिन्तम् श्रीविष्णुकवचस्तोत्र शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं शशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्तात् सदा पादौ पातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरो पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः हास्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषसागी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजापयत काले स्यात् परश्चाक्षरं परं
त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत्। श्रीनारायण स्तोत्र। नमो नमस्ते भगवज्जगद्गुरो नारायण प्राकृत दिव्यमूर्ते अनंत कल्याण गुणाकरस्त्वं दासे मयि प्रीततरस्य दास्याः। त्वं वासुदेवोऽसि जगन्निवासः क्षेमाय लोकस्य तपः करोसि योगेश्वरेषोपशमस्त आत्मा रामाधिपस्त्वं परहंस सद्गुरुः। विभुर्षीणां वृषभोऽक्षरात्मा जीवेश्वराणां च नियामकोऽसि साक्षी महापुरुष आत्मतन्त्रः कालो भवद्यद भ्रुकुटेर्महाश्च। सर्गादिलीला जगतां त्वमीश करोषि माया पुरुषात्मनेव तथाप्यकर्ता ननु निर्गुणोऽसि भूमा परब्रह्म परात्परश्च। सत्यः स्वयं ज्योतिरतर्क्यशक्तिस्त्वं ब्रह्मभूतात्मविचिन्त्य मूर्तिः। बृहद्व्रताचार्य महामुनीन्द्र कंदर्पदर्पा परहरा प्रताप। तपस्विनां ये रिपवः प्रसिद्धाः क्रोधो रसो मत्सरलोभमुख्याः। अप्याश्रमं तेऽपि कदापि वेष्टुं नेमं शमाह्येष तव प्रतापः। छन्दोमयो ज्ञानमयो मृताध्वा धर्मात्मको धर्म सर्गाभिपोष्टा उन्मूलिता धर्म सर्गो महात्मा त्वमव्ययश्चाक्षयो व्यक्तबन्धुः। निर्दोषरूपस्य तवाखिलाः क्रिया भवन्ति वै निर्गुणा निर्गुणस्य। धर्मार्थकामेप्सुभिरर्चनीयस्त्वमीश्वरो नाथ मुमुक्षुभिश्च। त्वं कालमायायमसंसृतिभ्यो महाभयात् पातुमेकः समर्थः। भक्तापराधाननवेक्ष्यमाणो महादयालुः किल भक्तवत्सलः। धृतावतारस्य हि नाम मात्रं रूपं च वायः स्मरेदन्तकाले सोऽपि प्रभो घोरमहागसङ्घात् सद्यो विमुक्तो दिवमाशु याति। तं त्वां विहायात्र तु यो मनुष्यो देहे त्रिधातावपि दैहिकेषु जायात्मयज्ञातिधनेषु संजते समायया वञ्चित एव मूढः। त्वद्भक्तियोग्यो नरदेह एव यम कामयन्तेऽपि च नाकसंस्थः। त्वद्भक्तिहीनहं हि दिवोऽपि सौख्यमहं तु जाने नरकेण तुल्यं। तपस्त्रिलोक्याः कुरुषे सुखाय तत्रापि ते भारतवासि पुंषु अनुग्रहो भूरितरो यदत्र कृतावतारो विचरन् विराजसे। तस्याश्रयं ये तव नात्र कुर्वते त एव शास्त्रे सुमता कृतघ्नाः। अतस्तवैकाश्रयमेव बाळं कुर्वत्यजस्रं मयि तेस्तु तुष्टिः। आदौ प्रेमवती वृषाङ्गजननं सन्नेकतीर्थाटनं दुष्कर्मोपशमं च साधुशरणं सद्धर्मसंस्थापनं। हिंसावर्जित भूरियज्ञकरणं मूर्तिप्रतिष्ठापनम् आर्यस्थापनमक्षराख्यगमनं सत्सङ्गि सज्जीवनम्। स्नातं चन्दनचर्चितं निजजनैः पुष्पस्त्रजालं कृतं प्रातः सूर्यमयूखसेवितमुखं श्रीचन्द्रशालोपरि धृत्वा रोटकमेकपाणितलके पङ्क्त्यान्यहस्तेन तं पुञ्जानं प्रविलोक्य सेवकगणान् वन्दे सदा स्वामिनम्। अथ मनसि शनैः स्थिरत्वमाप्ते
भगवति मानुषमूर्ति वासुदेवे निज हृदि पृथगेकमेकमङ्गं चरणतलादि विचिन्त्यमस्य पुंसाम् निज हृदि दृष्टिगोचरे तदीये ह्यवयवय एककेके पृथक् च चपलमपि मनः स्थिरं विधेयं व्रजति लयं खलु तेन तन्मलौघः ध्वजकमलकयवाङ्कुशोर्ध्वरेखा प्रमुखसुलक्षणलक्षिते च रम्ये अतिशयमृदुले च यावकाभे चरणतले मनसास्य चिन्तनीये अरुणनख शशाङ्कराजिकान्त्या हृतनिजचिन्तकहृत्तमोङ्घ्रियुगम क्रमलघुसमकोमलाङ्गुलीभिर्हृतनवपल्लवकान्ति चास्य चिन्त्यं निजजनमनसः प्रहर्षणार्थं परिधृतनूपुरसिञ्चितातिरम्यं स्वगतनिजजननाक्षिवृत्तिचोरं चरणयुगं हृदि चिन्तनीयमस्य किसलय मृदुले सुवृत्तजङ्घे क्रमपृथुलेऽथ सुवर्तुलौ च जानु करिकर सदृशं समं च पीनं निज हृदि शक्तियुगं च चिन्त्यमस्य मृदुघनसितसूक्ष्मदीर्घवासः परिदधदुत्तमहेमकाञ्चिनद्धं पृथुलकटियुगं च चिन्तनीयं निज हृदये चिरमस्य भक्तभर्तुः उदरमपि लसदवलित्रयान्तर गतशुभसभ्रमनिम्ननाभिकूपं हृदयमुरुसुगन्धिपुष्पहारं समविततं हृदि चिन्त्यमस्य तुङ्गं कनककटकशृङ्खलोर्मिकाभिर्लसदरुणां च निभं करद्वयं च दृढतरमतिरम्यबाहुयुगमं निज हृदयेस्य विचिन्त्यमङ्गदाढ्यं विविधमणिविशुद्धहेमसूत्र ग्रथितसुमौक्तिकहारहारिकण्ठः विगतशशकलाङ्क आस्य चन्द्रः स्त्रियमनसि सास्य चिरं च चिन्तनीयं मितहसितविशर्पिदन्तकान्ति प्रथनसमुज्ज्वलगण्डयुगममस्य नवनलिनदलायतं विचिन्त्यं निज हृदि चञ्चललोचनद्वयं च श्रवणयुगलमस्य कुण्डलश्रीर्बहुविधवष्पवयावतं च रम्यं तरदलघुविशालभालराजात् सतिलककुङ्कुमचन्द्रकश्च चिन्त्यः असिततिलकलक्ष्म्यदक्षगण्डे तिलकुसुमोत्तमनासिकान्तिकेऽस्ति विलसदसितबिन्दुरस्य वामे श्रवणपुटे भवतीति चिन्तनीयः विविधकुसुमशेखरालिराजत पटमुकुटं च शिरोस्य चिन्तयित्वा वदनकमलमेव चिन्तकेन स्मितमधुरं चिरकालमस्य चिन्तं श्रीविष्णुकवचस्तोत्र शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं शशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं
नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः। ऊर्ध्वं मे नन्दनी पातु अधस्तात् सदा। पादौ पातु सरोजाङ्गी अङ्गे पातु जनार्दनः। जानुनी मे जगन्नाथः ऊरो पातु त्रिविक्रमः। गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः। पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः। दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरी। करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः। कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः। नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः। कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः। हास्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः। भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः। मुखं मे पातु गोविन्दः शिखां गरुडवाहनः। मां शेषसायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः। पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः। सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः। इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम्। एवं जजापयत काले स्यात्परश्चाक्षरं परम्। त्रिसन्ध्यं यः पठेत् शुद्धः सर्वत्र विजयी भवेत्। श्रीनारायण स्तोत्र। नमो नमस्ते भगवज्जगद्गुरो नारायणा प्राकृत दिव्यमूर्ते। अनंत कल्याण गुणाकरस्त्वं दासे मयि प्रीततरस्य दास्याः। त्वं वासुदेवोऽसि जगन्निवासः क्षेमाय लोकस्य तपः करोसि। योगेश्वरेषोपशमस्त आत्मा रामाधिपस्त्वं परहंस सद्गुरुः। विभुर्षीणां वृषभोऽक्षरात्मा जीवेश्वराणां च नियामकोऽसि। साक्षी महापुरुष आत्मतन्त्रः कालो भवद्यद भ्रुकुटेर्महाश्च। सर्गादिलीला जगतां त्वमीश करोषि माया पुरुषात्मनेव। तथाप्यकर्ता ननु निर्गुणोऽसि भूमा परब्रह्म परात्परश्च। सत्यः स्वयं ज्योतिरतर्क्यशक्तिस्त्वं ब्रह्मभूतात्मविचिन्त्य मूर्तिः। बृहद्व्रताचार्य महामुनीन्द्र कंदर्पदर्पा परहरा प्रताप। तपस्विनां ये रिपवः प्रसिद्धाः क्रोधो रसो मत्सरलोभमुख्याः। अप्याश्रमं तेऽपि कदापि वेष्टुं नेमं शमाह्येष तव प्रतापः। छन्दोमयो ज्ञानमयो मृताध्वा धर्मात्मको धर्म सर्गाभिपोष्टा। उन्मूलिता धर्म सर्गो महात्मा त्वमव्ययश्चाक्षयो व्यक्तबन्धुः। निर्दोषरूपस्य तवाखिलाः क्रिया भवन्ति वै निर्गुणा निर्गुणस्य। धर्मार्थकामेप्सुभिरर्चनीयस्त्वमीश्वरो नाथ मुमुक्षुभिश्च। त्वं कालमायायमसंसृतिभ्यो महाभयात् पातुक्मेकः समर्थः। भक्तापराधाननवेक्ष्यमाणो महादयालुः किल भक्तवत्सलः। धृतावतारस्य हि नाम मात्रं रूपं च वायः स्मरेदन्तकाले। सोऽपि प्रभो घोरमहागसङ्घात् सद्यो विमुक्तो दिवमाशु याति। तं त्वां विहायात्र तु यो मनुष्यो देहे त्रिधातावपि दैहिकेषु। जायात्मयज्ञातिधनेषु संजते समायया वञ्चित एव मूढः।
त्वद्भक्तियोग्यो नरदेह एव यम कामयन्तेऽपि च नाकसंस्थः त्वद्भक्तिहीनहं हि दिवोऽपि सौख्यमहं तु जाने नरकेण तुल्यं तपस्त्रिलोक्याः कुरुषे सुखाय तत्रापि ते भारतवासि पुंषु अनुग्रहो भूरितरो यदत्र कृतावतारो विचरन् विराजसे तस्याश्रयं ये तव नात्र कुर्वते त एव शास्त्रे सुमता कृतघ्नाः अतस्तवैकाश्रयमेव बाळं कुर्वत्यजस्रं मयि तेऽस्तु तुष्टिः आदौ प्रेमवती वृषाङ्गजननं सन्नेकतीर्थाटनं दुष्कर्मोपशमं च साधुशरणं सद्धर्मसंस्थापनं हिंसावर्जितभूरियज्ञकरणं मूर्तिप्रतिष्ठापनम् आर्यस्थापनमक्षराख्यगमनं सत्सङ्गसज्जीवनम् स्नातं चन्दनचर्चितं निजजनैः पुष्पस्त्रजालं कृतं प्रातः सूर्यमयूखसेवितमुखं श्रीचन्द्रशालोपरि धृत्वा रोटकमेकपाणितलके पङ्क्त्यान्यहस्तेन तं पुञ्जानं प्रविलोक्य सेवकगणान् वन्दे सदा स्वामिनम् अथ मनसि शनैः स्थिरत्वमाप्ते भगवति मानुषमूर्ति वासुदेवे निज हृदि पृथगेकमेकमङ्गं चरणतलादिविचिन्त्यमस्य पुंसां निज हृदि दृष्टिगोचरे तदीये ह्यवयवय एककेके पृथक् च चपलमपि मनः स्थिरं विधेयं व्रजति लयं खलु तेन तन्मलौघः ध्वजकमलकयवाङ्कुशोर्ध्वरेखा प्रमुखसुलक्षणलक्षिते च रम्ये अतिशयमृदुले च यावकाभे चरणतले मनसास्य चिन्तनीये अरुणनखशशाङ्कराजिकान्त्या हृतनिजचिन्तकहृत्तमोङ्घ्रियुगम क्रमलघुसमकोमलाङ्गुलीभिर्हृतनवपल्लवकान्तिचास्य चिन्त्यं निजजनमनसः प्रहर्षणार्थं परिधृतनूपुरसिञ्चितातिरम्यं स्वगतनिजजननाक्षिवृत्तिचोरं चरणयुगं हृदि चिन्तनीयमस्य किसलय मृदुले सुवृत्तजङ्घे क्रमपृथुलेथ सुवर्तुलौ च जानु करिकर सदृशं समं च पीनं निज हृदि शक्तियुगं च चिन्त्यमस्य मृदुघनसितसूक्ष्मदीर्घवासः परिदधदुत्तमहेमकाञ्चिनद्धम् पृथुलकटियुगं च चिन्तनीयं निज हृदये चिरमस्य भक्तभर्तुः उदरमपि लसदवलित्रयान्तर गतशुभसभ्रमनिम्ननाभिकूपं हृदयमुरुसुगन्धिपुष्पहारं समविततं हृदि चिन्त्यमस्य तुङ्गं कनककटकशृङ्खलोर्मिकाभिर् लसदरुणां च निभं करद्वयं च दृढतरमतिरम्यबाहुयुगमं निज हृदयेस्य विचिन्त्यमङ्गदाढ्यं विविधमणिविशुद्धहेमसूत्र ग्रथितसुमौक्तिकहारहारिकण्ठः विगतशशकलाङ्क आस्य चन्द्रः स्त्रियमनसि सास्य चिरं च चिन्तनीयं मितहसितविशर्पिदन्तकान्ति प्रथनसमुज्ज्वलगण्डयुगममस्य नवनलिनदलायतं विचिन्त्यं निज हृदि चञ्चललोचनद्वयं च श्रवणयुगलमस्य कुण्डलश्रीर्
बहुविधवस्पवयावतं च रम्यं तरदलघुविशालभालराजात् सतिलककुङ्कुमचन्द्रकश्च चिन्त्यः असिततिलकलक्ष्म्यदक्षगण्डे तिलकुसुमोत्तमनासिकान्तिकेऽस्ति विलसदसितबिन्दुरस्य वामे श्रवणपुटे भवतीति चिन्तनीयः विविधकुसुमशेखरालिराजत पटमुकुटं च शिरोस्य चिन्तयित्वा वदनकमलमेव चिन्तकेन स्मितमधुरं चिरकालमस्य चिन्तनं श्रीविष्णुकवचस्तोत्र शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं शशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्तात् सदा पादौ पातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरो पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः हास्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषसागी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजापयत काले स्यात् परश्चाक्षरं परं त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत्। श्रीनारायणस्तोत्र नमो नमस्ते भगवज्जगद्गुरो नारायणाप्राकृत दिव्यमूर्ते अनन्तकल्याणगुणाकरस्त्वं दासे मयि प्रीततरस्य दास्याः त्वं वासुदेवोऽसि जगन्निवासः क्षेमाय लोकस्य तपः करोसि योगेश्वरेषोपशमस्त आत्मा रामाधिपस्त्वं परहंस सद्गुरुः विभुर्षीणां वृषभोऽक्षरात्मा जीवेश्वराणां च नियामकोऽसि साक्षी महापुरुष आत्मतन्त्रः कालो भवद्यद भ्रुकुटेर्महाश्च सर्गादिलीला जगतां त्वमीश करोषि माया पुरुषात्मनेव तथाप्यकर्ता ननु निर्गुणोऽसि भूमा परब्रह्म परात्परश्च
सत्यः स्वयं ज्योतिरतर्क्यशक्तिस्त्वं ब्रह्मभूतात्मविचिन्त्य मूर्तिः बृहद्व्रताचार्य महामुनीन्द्र कंदर्पदर्पा परहरा प्रताप तपस्विनां ये रिपवः प्रसिद्धाः क्रोधो रसो मत्सरलोभमुख्याः अप्याश्रमं तेऽपि कदापि वेष्टुं नेमं शमाह्येष तव प्रतापः छन्दोमयो ज्ञानमयो मृताध्वा धर्मात्मको धर्म सर्गाभिपोष्टा उन्मूलिता धर्म सर्गो महात्मा त्वमव्ययश्चाक्षयो व्यक्तबन्धुः निर्दोषरूपस्य तवाखिलाः क्रिया भवन्ति वै निर्गुणा निर्गुणस्य धर्मार्थकामेप्सुभिरर्चनीयस्त्वमीश्वरो नाथ मुमुक्षुभिश्च त्वमकालमायायमसंसृतिभ्यो महाभयात् पातुमेकः समर्थः भक्तापराधाननवेक्ष्यमाणो महादयालुः किल भक्तवत्सलः धृतावतारस्य हि नाम मात्रं रूपं च वा यः स्मरेदन्तकाले सोऽपि प्रभो घोरमहागसङ्घात् सद्यो विमुक्तो दिवमाशु याति तम त्वां विहायात्र तु यो मनुष्यो देहे त्रिधातावपि दैहिकेषु जायात्मयज्ञातिधनेषु संजते समायया वञ्चित एव मूढः त्वद्भक्तियोग्यो नरदेह एव यम कामयन्तेऽपि च नाकसंस्थः त्वद्भक्तिहीनहं हि दिवोऽपि सौख्यमहं तु जाने नरकेण तुल्यं तपस्त्रिलोक्याः कुरुषे सुखाय तत्रापि ते भारतवासि पुंषु अनुग्रहो भूरितरो यदत्र कृतावतारो विचरन् विराजसे तस्याश्रयं ये तव नात्र कुर्वते त एव शास्त्रे सुमता कृतघ्नाः अतस्तवैकाश्रयमेव बाढं कुर्वत्यजस्रं मयि ते स्तु तुष्टिः।